अधो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजभद्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्नविनायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोदसुरानन्दो मदोत्कटः हेरम्बशम्भरश्चम्भो लम्बकर्णो महाबल नन्दनोऽलम्पटो भीरु मेघनादो धनञ्जय विनायको विरूपाक्षो धीरशूरो वरप्रद महागणपतिरुद्धिप्रिया क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षा उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहन सिद्धिप्रियाः सिद्धपति सिद्धसिद्धिविनायकः। ॐ अविघ्नस्तुम्भुरु सिंहवाहनो मोहनप्रिया कटङ्कटो राजपुत्रा शाणकस्तंहितो मितः सुमुखच्छ कूष्माण्डसामनो सम्भूति बुद्धयो दुर्जयो देह भूपतिर्भुवनेशानो भूतानां पतिरव्ययम् विश्वकर्ता विश्वमुखा विश्वरूपो निजिघृणि कवि कविनामुषवो ब्रह्मण्यो ब्रह्मणस्पति ज्येष्ठराजोऽधिपति निधिप्रिया पतिप्रिया हिरण्मयपुरान्तस्था सूर्यमण्डलमध्यग वराहवीध्वजस्तिन्धूसलिलपूषदन्तविद् उमङ्गकेलिका सुखी मुक्तिदा कुलपालनः किरीटिकुण्डलीहारी वनमालि मनोमय वैमुख्यात दैत्यस्त्रीपदाहती जिदिक्षितः। ఓం గం గణపతయే నమః అనుకుంటే సద్యో జాతా స్వర్ణముంజామేకలీ దుర్మిత్తహృతు దుస్వప్న హృత్ప్రసాహానో గురినాథ ప్రతిష్ఠితः సురూప సర్వనేత్రాదివాసో వీరాసనాశ్రయः పీతాంబర కండకరదా కండేందు కృతశేఖరः చిత్రాంక శ్యామ దశనాపాల చంద్రా చతుర్భుజో యోగాధిపస్తారకస్తా పురుషో గజకర్ణకः గణాదిరాజో విజయస్థిరో గజపతి ధ్వజి దేవదేవ స్మర ప్రాణాదీపకో వాయుక్రీడకः విపత్తిద్వరదో నాదో నాద భిన్నాబలాహకः హరాహరాధనో మృత్యుంజయో వ్యాఘ్రాజినంబరः ఇచ్ఛాశక్తిధరో దేవత్రాతా దైత్య విమర్దనः శుంభువృత్రోద్భవా శంభో మోహకా శంభుర్యుభౌ శంభుతేజా శివా శోకహారీ గౌరీ సుతావः ఉమంగళ ఆజో గౌరి తేజో భూస్వర్ధురివः యజ్ఞకాయో మహానాదో గిరివర్మా శుభాసన సర్వాత్మ సర్వదేవాత్మా బ్రహ్మమూర్ధాకకర్తృధి బ్రహ్మాండ కుంభచిద్యోపబల స్వత్య శిరోరు।